ନମସ୍କାର। ଆସନ୍ତୁ ପଢ଼ିବା ଶ୍ରୀ ଗଣେଶଙ୍କର ସଙ୍କଟନାଶନ ମନ୍ତ୍ର ବା ଦ୍ୱାଦଶ ନାମ। ଓମ୍ ଶ୍ରୀ ଗଣେଶାୟ ନମଃ। प्रणन्यं शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्यं मायुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादश तु गजाननं द्वादशतानि नामानि त्रिसन्ध्या यः पठे नरः न च विघ्नभय तस्य सर्वसिद्धिकरो प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिस्तोत्र षण्मासे फलं लभेत् संवत्सरेण सिद्धि च लभेत नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे सङ्कटनाशन गणेशसूत्र सम्पूर्णम्।